सर्वे स्त्रीलिंग शब्दाः लघु परीक्षा पश्यामः का के काः का एक एका काः बहु का सिंग्युलर काः प्लूरल सिंग्युलर तथा प्लूरल एव अस्ति वैद्या अत्र उत्तरं लिखन्तु मार्जनी ब्रूम मार्जनी अहम् अत्र दर्शयामि मार्जनी अत्र उत्तरं लिखन्तु हां ईकार अंत अस्ति भवन्तः पश्यतु ईकार अंत अस्ति चेत् नदी नद्यौ नद्यः तदर्थे एव अत्र किम् आगच्छति एतत् लिखन्तु किम् लिखन्ति भवता बहुवचनम् एव लिखन्तु स्थालिका स्थालिका सर्वे जानन्ति प्लेट स्थालिका अत्र उत्तरं लिखन्तु तदनन्तरं द्विचक्रिकाः द्विचक्रिकाः हां द्विचक्रिकाः साइकल ग्रहरोधिका ग्रहरोधिका जानन्ति वा किम् अस्ति लिजार्ड बहुवचनं लिखन्तु नारी अत्र बहुवचनं लिखन्तु सूचिका पिन हां इंग्लिश मध्ये पिन वेल्लनी इन वेल्लनी एवरीवन नो आई एम कीपिंग दिस एज अ गेस फॉर यू ओके नर्तकी बहुवचनं लिखन्तु तदनन्तरं एतत् मालाः हां अत्र भवन्तः लिखन्तु एतत् स्त्रीलिंग शब्दाः लघु परीक्षा समाप्तम् अधुना तदनन्तरं वयं सर्वे पुल्लिंग शब्दानि पश्यामः अधुना वयं सर्वे पुल्लिंग शब्दाः तस्य लघु परीक्षा पश्यामः तेषां सर्वेषां लघु परीक्षा अधुना वयं पश्यामः कः सिंग्युलर के प्लूरल कः एकमेव के बहु वानरः एते के वृक्षः एते के एषः कः सिंहाः एषः सिंहाः एताः एते सिंहाः मयूराः बकः अस्य उत्तरं लिखन्तु शुकः अस्य उत्तरं लिखन्तु कच्छपः अस्य उत्तरं काकः बहुवचनं सुचिकः बहुवचनं घटाः बहुवचनं लिखितवती एकवचनं लिखन्तु अधुना समाप्तम्